कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्त्वं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणः प्रवृद्धा विषयप्रवालाः। अधश्च मूलानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदोपलभ्यते नातो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्त्वरिमावितव्यम् यस्मिन् कथा न निवर्तन्ति भूयः। त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्कतोषा अद्यामनित्यविरुद्धकामाः नैति मुक्ताः सुखतुण्डसंज्ञै दास्यन्ति मूढा परमव्ययं नातर्भासयते सूर्यः न शशाङ्को न पावकः यत्त्वं न निवर्तन्ते परमं मम।